मम पापनाशे पुष्पाञ्जलिर्मे सुमनो दधातु गृहान् ओंकारबिंदु संयुक्तं नित्यं ध्यायन्ति योगिनं कामदं मोक्षदं चैव कुलदेवाय नमो नमः। कुल देवता, स्थान देवता, प्रधान देवता, वास्तु देवता एवं सनातन धर्म पद्धति अनुसारेण पूजित सर्वदेवी देवताभ्यो नमः नमः। सर्वे विप्रगणाः सस्वर मध्यम गति से स्वस्ति वाचन करेंगे। हरि ओम। स्वस्ति न इंद्रो वृषभाः स्वस्ति नः भूगा विश्ववेदाः स्वस्ति न तार्क्ष्यो हरिकर्णेमिः स्वस्ति नो बृहस्पतिर्दधातु पयः पृथिव्यां पयो गरीषु पयो दिव्यन्तरिक्षे पयो दाः पयर्वतिः प्रदिशः सन्तु मयं वा विष्णोरलाटमति विष्णोः धनपत्रेस्तो विष्णोः सूर्यवसि विष्णोः दूरवसि विष्णवसि विष्णवे वा अग्निदेवता वायो देवता सूर्यो देवता चन्द्रमा देवता वसवो देवता रुद्रा देवता विद्या देवता मरुतो देवता विश्वे देवा देवता बृहस्पति देव इन्द्रो देवता वरुणो देवता योगौ शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्तिरूपदयः शान्तिः वनस्पतयः शान्ति विश्वे देवाः शान्ति ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः श्यामा शान्तिः यतो यतः स्वमेधसे ततो न भयं गुरो जन्नः गुरुप्रजाभ्यो भयन्नः पशुभ्यः विश्वानि देव सवितरुरितानि परासुर यद्भद्रं तन्नः सुर एतं देव सविगत्प्राहुर्बृहस्पतये ब्रह्मणि तेन यजपति तेन मा भव मनो ज्योतिजुगतामा यश बृहस्पति यजमिमं तनोर्गरिष्ठं जगरुं समिनं ददातु